कूर्म अनंत सहित सर्वेभ्यो देवेभ्यो नमो नमः। मंदिर निर्माण विधौ निर्विघ्नकर्तारः कल्याणकर्तारः क्षमा गो भूमि तथा च भगवान सहजानंद स्वामी ते देवाः प्रीयन्तान् न मम चरणकमलयोः मंत्रपुष्पाञ्जलिं दक्षिणाग्रदेवानि या ओं भूर्भुवस्वः यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां पदे पदे प्रार्थनापूर्वको नमस्कारान् समर्पयामि। ओं भूर्भुवस्वः विशेष अर्घ्यम् हरि ओं ओं भूर्भुवस्वः इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिः भवेत् जन्मनि जन्मनि मम संकल्पित कार्य सिद्धिः अनेन प्रवेश कर्मणा तथा च भूमिगत दोषाः उपशमिताः तथा च यथाशीघ्रं मन ईप्सित करम सकल मुमुक्षूणां मोक्षद्वार भूतम् इदं नूतन निर्माण विधौ सुखकरं क्षेमकरं विघ्नहरं च भूयात् तज्जलं फलमध्ये निवेद्य फलं च परमात्मने निवेदयेत्। ओं भूर्भुवस्वः भगवते नमो नमः। पुनर्हस्ते जलमादाय अनेन अनेन गणपति पूजनात् आरभ्य भगवतः पूजनं समारभ्य प्रवेशकर्मणि अद्य निर्विघ्नता संसिद्धिहेतवे कृतेन कर्मणा प्रारब्धितस्य कर्मणः पुण्यफलप्राप्तये च कृतं यद् कर्म तद् नूतन निर्माण विधौ निर्विघ्नकरं सुखदं क्षेमदं सम्भूयात्। कृतं यत् कर्म तत्कर्म भगवतः वामहस्तेऽर्पितमस्तु। ओं भूर्भुवस्वः भगवतः वामहस्तेऽर्पितमस्तु। ओं भूर्भुवस्वः नमस्कारान् समर्पयामि। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसा याशुः बुद्धिः पर्यवतिष्ठति।